अथातो कर्म जिज्ञासा। मित्राणि, अचिरातेव उत्सवमूर्तिः आगच्छति, सज्जीभवन्तु। एका रूपवती सुंदरी मंचे प्रविष्टवती। अखिलः जनसमूहः तस्याः एव प्रतीक्षाम् अकरोत्। तस्याः कृते प्रकोष्ठस्य केन्द्रस्थाने एकं सुशोभितम् आसन्दं स्थापितं। तस्मिन् आसन्दे सा शनैः शनैः उपाविशत्। तस्याः आप्ताः, सख्यः, इतरे जनाः तां शुभाशयान् दत्तवन्तः। एतस्मिन् जन्मदिनसमारोहे 50 जनाः आसन्। अपर्णा, यस्याः जन्मदिवसः आसीत्, सा जनसमूहं दृष्ट्वा आनन्दिता। अपर्णायाः बन्धु ज्येष्ठ अतिथीनां स्वागतं कृतवान्। सर्वाः नार्यः युवत्यः च अपर्णाम् एव पश्यन्त्यः आसन्। सा सर्वान् ज्येष्ठान् सविनयं नमनं कृतवती। सर्वेषाम् आशीर्वचनानि स्वीकृतवती। तस्याः माता ताम् औक्षणं कृतवती। जन्मदिनस्य उत्सवाचरणं मङ्गलदीपैः स्यात्, न तु सिक्थवर्तिकाभिः इति तस्याः पितरौ मन्यते स्म। केचन जनाः सिक्थवर्तिकाः निर्मापयन्ति, किन्तु इदम् अयोग्यम्। अस्माकं भारतीयसंस्काराः एव परिपालनीयाः। अस्तु, अपर्णायै मधुरपिष्टकं रोचते, अतः तस्याः पित्रा एकं सुन्दरं मधुरपिष्टकम् आनीतं। सा तत् कर्तितवती। तस्याः एका भगिनी तां सस्नेहम् एकं कवलम् आशयत्। अपराः बन्धुभगिन्यः अपि ताम् आशयन्। किञ्चित् कालादनन्तरं सङ्गीतम् आरब्धं। सङ्गीते युवकयुथस्य नृत्यम् आरभत। तावत्पर्यन्तं ज्येष्ठाः भोजनार्थम् उपाविशन्। सार्ध एककलाकपर्यन्तं युवकानां नृत्यं प्रचलितं। तदनन्तरं तु तस्याः पिताश्री सर्वान् आहूतवान्। अपर्णा तथा च तस्याः भ्रातरः, भगिन्यः, सख्यः च एते भोजनकक्षे आगतवन्तः। अत्र अपि शोभना भोजनावली आसीत्, न तु स्वपरिवेषणम्। स्थालिकायां नैके पदार्थाः एवं मिष्टान्नानि आसन्। आरब्धे भोजने पुनः माता एकं कवलम् अपर्णाम् आशयत्। इतरे जनाः अपि सानन्दम् अखादन्। सुन्दरं प्रभुतं च भोजनम् अभवत्। इदानीं सार्धकलाकपर्यन्तं छायाचित्रकार्यक्रमः प्रचलितः। शनैः शनैः सर्वे अतिथयः निर्गतवन्तः। अपर्णा, तस्याः पितरौ, युवतीयुथः च एते ततः प्रस्थितवन्तः। किञ्चित् कालादनन्तरं ते गृहम् आगतवन्तः। अपर्णा आदिनम् आनन्दिता आसीत्। गृहे आगते सति युवत्यः अपर्णायाः कक्षे आगतवत्यः। एका भगिनी सर्वासां कृते आपानकम् आनीतवती। अपर्णे, अद्य तव रूपं कियत् शोभनम् आसीत्। तव अलङ्करणं केन कृतम्? एका सखी पृष्टवती। आह्, सम्यक् स्मारितं त्वया। अहं सौन्दर्यप्रसाधिकायाः देयकं तु विस्मृतवती। अस्तु, ताम् अत्र एव आह्वयामि इति उक्त्वा अपर्णा सौन्दर्यप्रसाधिकाम् आहूतवती। जन्मदिनस्य समारोहस्य कृते सौन्दर्यप्रसाधिका ताम् अलङ्कृतवती। तेन एव अपर्णा इयती रूपाढ्या अभवत्। सर्वासां पुरतः अपर्णा तस्यै सौन्दर्यप्रसाधिकायै 25,000 रूप्यकाणि दत्तवती। सर्वाः साश्चर्यं प्रापशन्। सौन्दर्यप्रसाधिकायै 25,000 रूप्यकाणि? एतावत् धनं तु वयमपि प्रतिमासं न लभामहे। तद्धनम् एतया एकस्मिन्नेव दिने प्राप्तं। यदि इयं द्वयोः युवत्योः अलङ्करणं करोति चेत् तत्र एव 50,000 रूप्यकाणि प्राप्नोति। अहो भाग्यम्! एतादृशः वार्तालापः भूतः। आपानकं पीत्वा वार्तालापं समाप्य सर्वाः युवत्यः ततः प्रस्थितवत्यः। तासु युवतीषु एका युवती, वन्दना, तं वार्तालापं केवलं शृण्वन्ती आसीत्। एषा महाविद्यालयीना युवती स्वस्य भगिन्या सह, वसुधया सह प्रथमम् एव एतादृशे समारोहे आगतवती।
तत्र सर्वं सुशोभितं वातावरणं दृष्ट्वा सा प्रभावितवती। सायंकाले अपर्णायाः गृहे स्वस्य अग्रजया सह सा आगतवती। सर्वाभिः सह सा अपि ततः प्रस्थितवती। द्वे भगिन्यौ स्वगृहम् आगतवत्यौ। वन्दना जन्मदिनसमारोहस्य चिन्तने एव निद्राधीना। अन्येद्युः वसुधा यथा नित्यं 6 वादने जागरिता। दिनचर्या आरब्धा। सार्धकलाकोत्तरं वन्दना अपि जागरिता। वसुधा 8 वादने महाविद्यालयं गन्तुं सज्जीभूता। वन्दना अद्य अपि तस्मिन् एव चिन्तने मग्ना आसीत्। वन्दु, अद्य महाविद्यालयं न गच्छसि वा? आम्, गच्छामि। अक्का, मया किञ्चित् वक्तव्यम्। इदानीं तु किमपि न उक्त्वा सत्वरं सज्जीभव, आवाम् एकत्र गच्छावः। 7:30 वादनपर्यन्तं द्वे भगिन्यौ महाविद्यालयम् अगच्छताम्। वसुधा पारङ्गतपदविकायाः अन्तिमवर्षे पठति स्म। वन्दना कोविदपदविकायाः द्वितीयवर्षे पठति स्म। 10:30 वादने वसुधा सखिभिः सह महाविद्यालयस्य उपाहारगृहे आगतवती। तत्र वार्तालापः जातः। सम्प्रति अन्तिमवर्षमस्ति, अग्रे किं कुर्यात्, कां विद्याशाखां चिनुयात्, धनार्जनार्थं किं कुर्यात्, इदं सर्वं दृढीकर्तुम् अयमेव योग्यः समयः। अस्मात् वार्तालापात् ताभिः निर्णीतं यत् अपर्णायाः गृहे सम्मिलामः, तत्र परस्परचर्चा किमपि दृढीकुर्मः। 2:30 वादने महाविद्यालयात् वसुधा वन्दना च गृहं प्रत्यागच्छताम्। तदा माता तयोः कृते भोजनं परिवेषयितुं महानसे गतवती। वसुधा अवदत्, अम्ब, मत्कृते भोजनं मा परिवेषय। किमर्थं, महाविद्यालये खादितवती वा? न, 3 वादने अहम् अपर्णायाः गृहं गच्छामि। तत्र अपराः सख्याः अपि आगच्छन्ति। अपर्णा उपाहारगृहात् कानिचन व्यञ्जनानि आनयिष्यति। ह्यः एव तस्याः जन्मदिनः सम्पन्नः, तर्हि पुनरेकवारं सर्वाः आगच्छन्ति। किमर्थं? गहनचर्चासत्रार्थं। सम्प्रति वयम् अन्तिमवर्षे पठामः। एतदनन्तरं किं कुर्यात्, धनार्जनस्य के उचिताः पर्यायाः, अध्ययनस्य के पर्यायाः, तद्विषये मन्त्रयितुं वयं सम्मिलामः। अक्का, अहमपि त्वया सह आगच्छामि वा? वन्दना पृष्टवती। त्वम् इदानीं कोविदपदविकायां पठसि, तत् चर्चासत्रं त्वत्कृते अनुपयुक्तम्। किन्तु अहमपि किञ्चित् कालोत्तरं पारङ्गतपदविकायां पठिष्यामि। यत् चर्चासत्रम् अद्य त्वत्कृते आवश्यकं, तत् वर्षद्वयोत्तरं मत्कृते अपि आवश्यकं भविष्यति। किं नु खलु अद्य एव अस्मिन् चर्चासत्रे आगच्छामि? यथा इच्छसि भगिनी, आवां गच्छावः, इति उक्त्वा वसुधा कक्षे गतवती। 3 वादने द्वे भगिन्यौ प्रातिष्ठताम्। सार्धकलाकोत्तरम् अपर्णायाः गृहम् आगच्छताम्। तत्र पूर्वमेव सखीपञ्चकः सम्मिलितः। अपर्णायाः पिताश्री स्वस्य मित्रम् आहूतवान्, यः शैक्षणिकं समुपदेशनं करोति। सः परिचयं कारयितवान्। अयं मम सुहृदः, अद्य अयमेव युष्मान् मार्गदर्शनं करोति। तदनन्तरं समुपदेशकमहोदयः सर्वाभिः सह समवदत्। अध्ययनसहितं धनार्जनस्य पर्यायान् अकीर्तयत्। सर्वाः युवत्यः तं प्रश्नान् अपृच्छन्। समुपदेशकमहोदयेन प्रश्नानां निराकरणं कृतं। धनार्जनार्थम् उद्यमः, व्यवसायः, भृत्यत्वम् एते पर्यायाः तेन सूचिताः। कुत्रचित् पारङ्गतपदविकायाः अनन्तरं प्रशिक्षणम् आवश्यकम्। उद्यमस्य कृते प्रथमं पूर्ववित्तव्यवस्था आवश्यका। कोऽपि उद्यमः निवेशेन विना न आरभते। वन्दना सर्वं शृण्वन्ती आसीत्। क्षम्यतां महोदय, मया अपि किञ्चित् प्रष्टव्यं। पृच्छामि वा? श्श्, वन्दु, तूष्णीं तिष्ठ। वसुधे, अत्र कोऽपि कमपि प्रष्टुम् अर्हति, मा रोधय। आम्, पृच्छ, समुपदेशकमहोदयः अवदत्।
निवेशेन विना उद्यमः अशक्यः इति अत्र भवता उक्तम्। अथ किं सर्वथा अशक्यः? किन्तु केचन उद्यमाः विना निवेशं शक्याः इति मन्ये। तत्प्रकारकाः उद्यमाः धनार्जनार्थम् अपि समीचीनाः। एवं वा? तर्हि बहु शोभनम्। अहं यथा ज्ञानं सर्वं साद्यन्तं कथितवान्। अग्रे किं कुर्यात् इति यूयं दृढीकृत। अस्तु, युष्माकं पन्थानः शुभाः सन्तु इति उक्त्वा समुपदेशकमहोदयः चर्चासत्रस्य समापनम् अकरोत्। अपर्णाया पिता तस्मै सादरम् उपहारं दत्तवान्। महोदये बहिः गते सति अपर्णा स्वस्य सखीवर्गस्य कृते उपहारगृहात् आनीतानि व्यञ्जनानि परिवेशितवती। सर्वाः युवत्यः सानन्दं भोजनं कृतवत्यः। वन्दना तु नूतने विषये चिन्तनम् आरब्धवती। सा वसुधया सह गृहं प्रत्यागतवती। रात्रौ शयनकक्षे भगिन्यौ आगतवत्यौ। अक्का, मया किञ्चित् वक्तव्यम्। त्वया प्रभाते अपि उक्तं। वद अधुना। अक्का, अद्य चर्चासत्रं समीचीनं भूतं। सप्ताहद्वयोत्तरं विरामाः सन्ति। तेषु विरामेषु अहमपि धनार्जनं करोमि। यद्यपि अहं कोविदपदविकायां पठामि, तथापि सद्यतः स्वस्य उद्यमविकासं करोमि। प्रथमः कल्पवन्धु, किं करोषि विरामेषु? तत् सम्प्रति न कथयामि। यथा कालं त्वं सम्यक् अवगच्छसि। बाढं, मम शुभाशयाः सन्ति। तव उद्यमः यशस्वी भवेत्। इदानीं सुखेन स्वपिहि। श्वः महाविद्यालयं गन्तव्यम्। वन्दना ज्येष्ठभगिन्या सह वार्तालापं कृत्वा सत्वरं सुप्तवती। वसुधा तु चिन्तनमग्ना भूता। वन्दना तस्मात् चर्चासत्रात् बहु प्रभाविता। किं सा सत्यमेव उद्यमं कर्तुं प्रोत्साहिता? किन्तु सम्प्रति तया अध्ययनं करणीयं। तदनन्तरम् एव धनार्जनविषये चिन्तनीयम्। अस्तु, अयम् उत्साहः अल्पकालिकः स्यात्। श्वः प्रभाते वन्दना तद्विषये विस्मरिष्यति। निशोत्तरं नवदिवसः प्राकाशत्। सर्वे कुटुम्बिनः यथा नित्यं शुचिर्भूत्वा प्रातर्भोजनाय महानसे सम्मिलिताः। मया किञ्चित् वक्तव्यम्। ह्यः रात्रौ अहम् अक्कया सह वार्तालापं कृतवती। अद्य मम निर्णयः सुष्ठुः जातः। समाप्ते शैक्षणिकवर्षे विरामकाले अहमपि उद्यमं करोमि। किम् उक्तं त्वया? उद्यमं करोषि? किन्तु किं प्रकारकम् उद्यमं? कुत्र करोषि? कथं करोषि? तदर्थं वित्तव्यवस्था? माता साश्चर्यं पृष्टवती। अम्ब अलं चिन्तया। न कापि वित्तस्य आवश्यकता। अहम् अस्माकं गृहे आवयोः कक्षे एव उद्यमं करोमि। केवलम् अनुमतिम् इच्छामि। तात, भवतः अनुमतिः अस्ति वा? आं वत्से, यत् ते मनसि अस्ति तत् सर्वं पूर्णं भवतु। किन्तु त्वया न कथितं। कम् उद्यमं करोषि? अहं सौन्दर्यप्रसाधिकायाः उद्यमं करोमि। इदं वाक्यम् आकर्ण्य पिता केवलं वसुधां प्रति अपश्यत्। एषः चर्चासत्रस्य परिणामः ननु। माता वन्दनां शाकानि क्रीणातुम् आपणं प्रेषितवती। वन्दना गृहात् बहिः अगच्छत्। वसुधा स्वपितरं सर्वम् अकीर्तयत्। अपर्णायाः जन्मदिनसमारोहः, तस्याः सौन्दर्यप्रसाधिकायाः उद्यमः, तया अर्जितं प्रभूतं धनं, ह्यः भूतं चर्चासत्रं, सर्वमेव। हे भगवन्, अधुना किं कुर्यात्? वन्दनां कथं मार्गदर्शनं कुर्यात्? तत् मार्गदर्शनमपि कः करिष्यति? चिन्ताकुला माता उक्तवती। अनुभवः एव महागुरुः। अनुभवः एव तां सम्यक् पाठयिष्यति यत् दिवास्वप्नात् मनोराज्यात् कर्म एव श्रेष्ठतरम्। पिता वसुधाम् एकम् उपायम् अकथयत्। एषः उपायः मात्रे अपि अरोचत्। एतेन उपायेन वन्दना किञ्चित् कालपर्यन्तं दुःखी भवति, परन्तु सा कर्मणः महत्त्वं, कर्मणः श्रेष्ठत्वं सम्यक् अवगच्छति।
तस्यां रात्रौ वन्दना शयनकक्षं स्वच्छीकृतवती। तत्र 2 आसन्दौ एकाम् उत्पीठिकां च आधत्तवती। सा सङ्गणके एकं सुन्दरं विज्ञापनं निर्मितवती। तस्य विज्ञापनस्य काचन छायाकृतिः अक्कायै दत्तवती। विज्ञापनम् अन्तर्जाले अपि प्रसिद्धम्। वन्दु, मासार्धोत्तरं महाविद्यालयस्य परीक्षा वर्तते, अध्ययनमपि कुरु। आम्, यद्यपि भविष्यकाले धनार्जनं करोमि, तथापि सम्प्रति तु अध्ययनम् एव करोमि। ततः वन्दना सर्वं विस्मृत्य मनःपूर्वकम् अध्ययनम् आरब्धवती। मासोत्तरं महाविद्यालयिनः परीक्षाः समाप्ताः। इदानीं विरामकालः। तत्सहितम् उर्वशी सौन्दर्यप्रसाधनालयम् अपि उद्घाटितम्। वन्दु, तुभ्यं नैके शुभाशयाः, पितरौ अवदताम्। धन्यवादाः, इत्यत्र अक्कायाः अपि योगदानम् अस्ति। वन्दना सोत्साहं कक्षे स्थितवती। विज्ञापने तया अक्कायाः चलभाषाक्रमाङ्कः लिखितः, गृहस्य दूरभाषाक्रमाङ्कः अपि लिखितः, किन्तु आदिवसं न कोऽपि सम्पर्कं कृतवान्, न कोऽपि आगतवान्। रात्रौ वन्दना सखेदं पर्यङ्के उपविष्टवती। वसुधा तस्याः अवस्थां दृष्ट्वा दुःखिता। अन्यद्युः यथा नित्यं सर्वेषां दिनचर्या आरब्धा। वन्दना विरामदिवसे अपि सत्वरं सज्जीभूत्वा सौन्दर्यप्रसाधनालयं पुनः नवोत्साहेन उद्घाटितवती। सम्प्रति अन्तर्जाले किमपि विज्ञापनं वायुवेगेन सर्वत्र प्रसरति, तर्हि मया प्रसारितं विज्ञापनं केनापि नैव दृष्टं। किमर्थम्? अपरं साधुतरं विज्ञापनं निर्मीयात् वा? वन्दना विचारभङ्गा आसीत्। तदा एव एका युवती सौन्दर्यप्रसाधनालयम् आगतवती। तां दृष्ट्वा वन्दना किञ्चित् अतुष्यत्। सुप्रभातं, किम् इच्छति भवती? इदं तव सौन्दर्यप्रसाधनालयं नूतनम् अस्ति वा? सा युवती पृष्टवती। आम्, भवत्या अन्तर्जाले दृष्टं वा? किन्तु सौन्दर्यप्रसाधनविषये सर्वं सम्यक् जानासि किल? नात्र संशयः। भवती किम् इच्छति? मया पेडिक्यूर् कर्तव्यम्। वन्दना ताम् आसन्दे उपविष्टुं प्रार्थ्य सोत्साहं सर्वाणि वस्तूनि सज्जीकृतवती। अन्तर्जाले चरणसम्मार्जनस्य प्रक्रियाविषयकं यद् यद् दृष्टं तत् सर्वम् एकवारं स्मृतवती। एकस्यां द्रोण्याम् अनुष्ण अशीतं जलं गृहीत्वा तस्मिन् जले लवणं निम्बुकं च मिश्रितवती। एतस्मिन् जले चरणौ स्थापयतु, 10 निमिषपर्यन्तम् एवमेव तिष्ठतु, वन्दना उक्तवती। किमर्थम्? इयं चरणसम्मार्जनस्य प्रथमा क्रिया। किन्तु मम चर्म संवेदनशीलमस्ति। निम्बुकस्य आम्लधर्मं कदापि न सहितुं शक्नोमि। अलं चिन्तया। न किमपि हानिकारकम्। शनैः शनैः भवत्याः चरणौ द्रोण्यां स्थापयतु। सा युवती तथा कृतवती। 15 निमिषोत्तरं वन्दना दन्तकूर्चं गृहीत्वा तस्याः युवत्याः एकस्य चरणस्य जानु स्वच्छीकर्तुम् आरब्धवती। इदं किं करोषि? इयं द्वितीया क्रिया किल? आम्, अनेन कूर्चेन अखिलं चरणं स्वच्छीकरोतु। अत्र सौन्दर्यप्रसाधिका का अस्ति? अहमेव अस्मि, किन्तु तर्हि अहं किमर्थं करोमि? एतत्तु त्वया एव कर्तव्यम्। तदर्थं धनमपि गृह्णासि, तूष्णीं निजकार्यं कुरु, इति उक्त्वा सा युवती चरणं प्रसार्य वन्दनां चरणं सम्मार्जितुम् आदिष्टवती। 15 निमिषपर्यन्तं वन्दना स्वस्य हस्तेन तस्याः युवत्याः चरणं मार्जितवती। तस्याः 2 अपि हस्तौ बहु अस्वच्छौ, पादतलौ अपि अस्वच्छौ आस्ताम्। अयि मूर्खे, प्रतिदिनं भोजनं करोषि उत न करोषि? हस्तौ शक्तिशून्यौ वा? सुष्ठुतया मार्जय। इदम् आकर्ण्य वन्दना किञ्चित् कुपितवती, किन्तु ग्राहकदेवो भव इति मत्वा शान्ततया तस्याः चरणौ मार्जितवती। सा युवती अपि 2 कलाकपर्यन्तं यथेच्छं स्वस्य सेवां कारयितवती। चरणसम्मार्जनेन सहितं हस्तसम्मार्जनं, तैलसमुक्षणम् इत्यादयः कारयितवती।
अधुना वन्दना असीदत्। तव मूल्यं गृहाण, त्वत्कृते एतावत् मूल्यं पर्याप्तम् इति उक्त्वा सा वन्दनायै 40 रूप्यकाणि दत्तवती। ततः च प्रस्थितवती। एतावती तु मातुः अपि सेवा न कृता मया। एषा युवती प्रदीर्घां सेवां कारयित्वा केवलं 40 रूप्यकाणि दत्तवती। वन्दना अस्मात् अनुभवात् बहु दुःखिता। तस्याः मनसि या सुन्दरी कल्पना आसीत् सा पूर्णतया विच्छिन्ना। सा तत्र एव भूमौ सदुःखम् उपविष्टवती। उर्वशी सौन्दर्यप्रसाधनालयात् प्रस्थिता सा युवती बहिः वसुधया दृष्टा। अकस्मात् सा युवती बहु अरोदत्। अनु, मा रोदिः, तत्र किम् अभवत् तत्सर्वं मां कथय, वसुधा उक्तवती। वसु, प्रथमं तु मां क्षमस्व। अहं तव प्रियभगिन्या सह अयोग्यं वर्तनं कृतवती। तादृशं वर्तनं कर्तुम् अहमेव तां तत्र प्रेषितवती। इदानीं वन्दु सम्यक् ज्ञास्यति यत् कोऽपि उद्यमः कष्टेन, निवेशेन, अभ्यासेन एवं च अध्ययनेन विना अशक्येषु अशक्यः। वन्दना त्वां न अभिजानाति, अत एव अहं त्वाम् आहूतवती। वस्तुतः इदं कार्यं पिताश्री एव निर्दिष्टवान्। आवां तु तस्य आदेशस्य पालनं कुर्वः। किन्तु सौन्दर्यप्रसाधनालयस्य उद्यमं कर्तुं तव भगिनी कथम् उत्सुका? अयम् उपायः कुतः उत्पन्नः? सा तु कियती अध्ययनतत्परा, अध्ययनप्रिया अस्ति। तर्हि अयं धनार्जनस्य विचारः? तदा वसुधा तां सर्वम् अकीर्तयत्। अपर्णायाः सौन्दर्यप्रसाधिकायाः धनार्जनं दृष्ट्वा वन्दना अपि तादृशं धनार्जनं कर्तुम् इच्छितवती। किन्तु धनार्जनं कर्तुं प्रथमं यथा विशिष्टं विद्यार्जनं कुर्यात् इति सर्वथा विस्मृतवती। किमपि कर्म अकृत्वा एव कर्मणः फलम् इच्छितवती। अद्य तया केवलं मनोराज्यस्य फलं प्राप्तम्। तस्यां रात्रौ वसुधा तथा च पितरौ उर्वशी सौन्दर्यप्रसाधनालये प्राविशन्। तत्र भूमौ एका जलभरिता द्रोणी, मलिनानि वस्त्राणि तथा च 20 रूप्यकाणां 2 धनपत्रे आसन्। तत्र भूमौ एव वन्दना अधोमुखी सखेदम् उपविष्टवती। वसुधा तस्याः समीपं गतवती। तदा एव ताम् आलिङ्ग्य सा बहु अरोदत्। वन्दु, मा रोदिः, शान्ता भव। त्वं भविष्यत्काले एतस्मात् अपि प्रभूतं धनं प्राप्स्यसि। तव सौन्दर्यप्रसाधनालयम् अस्माकं महानगरे विख्यातं भविष्यति। केवलं तदर्थं प्रभूतम् अध्ययनम् अभ्यसनं च कुरु। वत्से, मनोराज्यस्य फलात् कर्मणः फलं स्वादुतरम्, पिताश्री उक्तवान्। अपर्णायाः सौन्दर्यप्रसाधिका तस्मिन् दिने 25,000 रूप्यकाणि लब्धवती। किन्तु एतत् धनार्जनं परिश्रमेण भूतं। तया प्रथमं सौन्दर्यप्रसाधिकायाः यथायोग्यम् अध्ययनं पूर्णीकृतं। तया वारं वारम् अभ्यासः कृतः। तदनन्तरं स्वस्य मातुः आभूषणानि विक्रीय महानगरे योग्यस्थाने तया एककक्षीयं सौन्दर्यप्रसाधनालयं निर्मितं। वर्षत्रयोत्तरं तस्याः परिश्रमात् तत् विशालं जातम्। अधुना सा तस्मात् उद्यमात् प्रतिदिनं प्रभूतं धनं प्राप्नोति। वन्दु, त्वया तु केवलं धनं दृष्टं, न तु तया कृताः परिश्रमाः, माता उक्तवती। इदम् आकर्ण्य वन्दना स्वस्य प्रमादं ज्ञातवती। परिश्रमस्य, कर्मणः च महत्त्वम् अवगतवती। मातुः, पितुः एवं च अक्कायाः क्षमां याचितवती। तदा एव कक्षे सा युवती प्रविष्टवती या प्रभाते सौन्दर्यप्रसाधनालयं पेडिक्यूर् कर्तुम् आगतवती। वन्दने, मां क्षमस्व। प्रभाते अहं त्वया सह अयोग्यम् अपमानगर्भं वर्तनं कृतवती। अहं वसुधायाः सखी अस्मि। जन्मदिनसमारोहे अहं न आगतवती, अतः वसुधा मां प्रेषितवती। अवगतं, मया सर्वमेव अवगतम्। इदानीं मनःपूर्वकम् अध्ययनं करोमि, तदनन्तरम् एव धनार्जनं करोमि। सर्वे अस्मयन्। सत्यमेव, मनोराज्यस्य फलात् कर्मणः फलं स्वादुतरम्, अधिकं मधुरम्।